ॐ वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं भरते कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। अथ चतुर्थोऽध्यायः ध्यानम्। ॐ कालाभ्राभां कटाक्षैररिकुलभयदां मौलिबद्धेन्दुरेखाम् शङ्खं चक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तीं त्रिनेत्राम् सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीम् ध्यायेद्दुर्गां जयाख्यां त्रिदश परिवृतां सेवितां सिद्धिकामैः। ॐ ऋषिरुवाच। You can start, Sundaraji, followed by Shantaji, Geetaji, and finally Renukaji. From Dhyanam Sharanji. Yes, one time is enough. Om Dhyanam Om Kalabhrabham Katakshailarikulabhayadam Maulibadhendurekham Shankhan Chakram Kripanam Trishikamapi Karairudvahantin Trinetram सिंहस्कन्धाधिरूढान् त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेद्दुर्गां जयाख्यां त्रिदश परिवृतां सेवितां सिद्धिकामैः। ॐ ऋषिरुवाच। ध्यानम् ॐ कालाभ्राभां कटाक्षैररिकुलभयदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनम् अखिलं तेजसा पूरयन्तीं ध्यायेद्दुर्गां जयाख्यां त्रिदश परिवृतां सेवितां सिद्धिकामैः। अथ ॐ ऋषिरुवाच। ध्यानम् ध्यानम् ॐ सॉरी जी ध्यानम् कालाभ्राभां कटाक्षैररिकुलभयदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्याये दुर्गां जयाख्यां त्रिदश परिवृतां सेवितां सिद्धिकामैः। ॐ ऋषिरुवाच। ध्यानम् ॐ कालाभ्राभां कटाक्षैररिकुलभयदां मौलिबद्धेन्दुरेखां शङ्खं चक्रं कृपाणं त्रिशिखमपि करैरुद्वहन्तीं त्रिनेत्रां सिंहस्कन्धाधिरूढां त्रिभुवनमखिलं तेजसा पूरयन्तीं ध्यायेद्दुर्गां जयाख्यां
त्रिदश परिवृतां सेवितां सिद्धिकामैः ॐ ऋषिरुवाच ॐ ऋषिरुवाच श्लोक नंबर 21 दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथैतदविचिन्त्यमतुल्यमन्यैः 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 दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथैतदविचिन्त्य मतुल्यमन्यैः दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथैतदविचिन्त्य मतुल्यमन्यैः दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तदैतदविचिन्त्यम् अतुल्यमन्यैः दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तदैतदविचिन्त्यम् अतुल्यमन्यैः दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथैतदविचिन्त्यमतुल्यमन्यैः दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथैतदविचिन्त्यमतुल्यमन्यैः वीर्यं च हन्तृहृतदेव पराक्रमाणां वैरिष्वपि प्रकटितैव दया त्वयेत्थम् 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 वीर्यं च हन्तृहृतदेव पराक्रमाणां वैरिष्वपि प्रकटितैव दया त्वयेथम् वीर्यं च हन्तृहृतदेव पराक्रमाणां वैरिष्वपि प्रकटितैव दया त्वयेथम् दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथैतदविचिन्त्यमतुल्यमन्यैः वीर्यं च हन्तृहृतदेव पराक्रमाणां वैरिष्वपि प्रकटितैव दया त्वयेत्थम् दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथैतदविचिन्त्यमतुल्यमन्यैः वीर्यं च हन्तृहृतदेव पराक्रमाणां वैरिष्वपि प्रकटितैव दया त्वयेत्थम् दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथैतदविचिन्त्यमतुल्यमन्यैः
वीर्यञ्च हन्तृहृतदेवपराक्रमाणां वैरिष्वपि प्रकटितैव दया त्वयेत्थम् दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथैतदविचिन्त्यमतुल्यमन्यैः वीर्यञ्च हन्तृहृतदेवपराक्रमाणां वैरिष्वपि प्रकटितैव दया त्वयेत्थम् दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथैतदविचिन्त्यमतुल्यमन्यैः वीर्यं च हन्तृहृत देवपराक्रमाणां वैरिष्वपि प्रकटितैव दया त्वयेत्थम् दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथैतदविचिन्त्यमतुल्यमन्यैः वीर्यं च हन्तृ हृतदेवपराक्रमाणां वैरिष्वपि प्रकटितैव दया त्वयेत्थम् दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथैतदविचिन्त्यमतुल्यमन्यैः वीर्यं च हन्तृहृतदेवपराक्रमाणां वैरिष्वपि प्रकटितैव दया त्वयेत्थम् दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथैतदविचिन्त्यमतुल्यमन्यैः वीर्यं च हन्तृहृतदेवपराक्रमाणां वैरिष्वपि प्रकटितैव दया त्वयेत्थम् दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथैतदविचिन्त्यमतुल्यमन्यैः वीर्यं च हन्तृहृतदेवपराक्रमाणां वैरिष्वपि प्रकटितैव दया त्वयेत्थम् दुर्वृत्तवृत्तशमनं तव देवि शीलं रूपं तथैतदविचिन्त्यमतुल्यमन्यैः वीर्यं च हन्तृहृतदेवपराक्रमाणां वैरिष्वपि प्रकटितैव दया त्वयेत्थम् हे देवी तव शीलं दुर्वृत्तशमनम् अस्ति. शीलं स्वभाव nature. Devi Sambodhana, your nature, Durvritta. Vritta is behavior, action. Durvritta, Durjananam, Vritta, action. Shamanam is destroyer, reducing or destroying. So your nature is of the destruction of Durvritta, Durvrittanam Vritta, destroying the actions of the Adharmika. And Tava Rupam, again Tava here to correct. Tava Rupam, Tata Eva Tava Rupam, Avichintyam, it is beyond conception, inconceivable. Anyahi, Atulyam, it is Atulya, it is incomparable, and it is Anyahi, not comparable with others, therefore difficult to think of, conceive of your Rupam, your form. Ritadeva Parakramanam. So Ritadeva Parakramam referring to Asura. Instead of saying Asuranam, Ritaha Deva Parakramaha Egi Te compound. Asurana Mityaha. Those who have taken away or destroyed the Parakrama of the Devas. Who are the Asuras? So Asurana, Ritadeva Parakramanam Viryam Antru Viryam. So your Viryam is the destroyer of the Asuras. Ritadeva Parakramanam Asuranam Viryam Antraviryam. So your Viryam is Apusakalinga, therefore Antru. Also Napumsakalinga. Your Viryam is the destroyer of the Parakrama of the Asuras. And because Devi killed the Asuras in the Yuddha, Sangrame, Yuddhe, therefore it is also a form of compassion of the Devi towards the enemies. So Vairishu api,
prakatita daya tvaya, by you ittam, in this way, in this manner, yuddha kshetre, prakatita, your daya, your compassion, prakatita tvaya, by you, daya prakatita, towards enemies, vairishu api. So asuras were killed by the hands of the Devi. That itself is a blessing for them. So, so that is also. See, killed by Devi, killed by Rama, it's a blessing. Ravana has got a blessing. It's a blessing in disguise. Though he is an Asura, Ravana, Hiranyakasipu, Hiranyaksha, but they were killed by Bhagavan himself. So that is proper as a blessing. Even Karna also. Similarly here also. So even the enemies, the Vairishu Api, she has exhibited her compassion by killing them in the battle. Tvaya ittam, in this way, kutra sangrame yuddhe, prakatita daya prakatita tvaya vairishu api, towards the enemies. Okay, then next shloka. Kenopama bhavatu tesya parakramasya rupam cha shatrubhayakadyati harikutra. Kenopama bhavatu tesya parakramasya rupam cha shatrubhayakadyati harikutra. केनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकार्यति हारिकुत्र केनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकार्यति हारिकुत्र केनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रु भयकार्यति हारिकुत्र केनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रु भयकार्यति हारिकुत्र केनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकार्यति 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 हारिकुत्र चित्ते कृपा समर निष्ठुरथा च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि चित्ते कृपा समर निष्ठुरथा च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि केनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकार्यति हारिकुत्र चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि केनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकार्यति हारिकुत्र चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि
केनोपमा भवतु तेऽस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारि कुत्र चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि केनोपमा भवतु तेऽस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारि कुत्र चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि केनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकार्य तिहारि कुत्र चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव ते देवि वरदे भुवनत्रयेऽपि केनोपमा भवतु तेस्य पराक्रमस्य रूपं च भयकार्यतिहारि कुत्र चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि केनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारि कुत्र चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि केनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकार्यतिहारि कुत्र चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि केनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकारतिहारि कुत्र चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि केनोपमा भवतु तेस्य पराक्रमस्य रूपं च शत्रुभयकारतिहारि कुत्र चित्ते कृपा समरनिष्ठुरता च दृष्टा त्वय्येव देवि वरदे भुवनत्रयेऽपि हे Devi, हे Varade Sambodhana. Bhuvanatraye api, in all the three lokas. Kena upama bhavatu. Upama is comparison. So you don't have any comparison. Kena is by what? By which it can be compared. See, Aksheparte Prashnaha. You are incomparable. Bhuvanatrayepi upama nasti. Bhavasadrishaha kimapi nasti. Kopi nasti. Not Asya Parakramasya. Your Parakrama has got no comparison in all the three lokas. Bhuvanatraye Asya Parakramasya Upama Kena Bhavatu Te Tava Asya Parakramasya of Parakrama, this valor of yours, doesn't have any Upama, doesn't have any comparison. And Shatrabhaya Karya Tihari. Here the some sandhi is. What is a sandhi? How do you split this? Hmm? Two words are there. Shatru Bhayakari and Atihari. You have to split like that. Shatru Bhayakari and Atihari. Tava Rupam. So Kutra asti. Kutra Kena Upama Kutra asti. So Bhuvanatraye Nasti. Therefore Kutra asti. Kutrapi Nasti. Okay. Fine. Or Kutra. We'll see Kutra can be added to the next line. Then Tava Rupam, Tava Te is a Te, Tava Rupam, Shatru Bhayaha, Bhayakari. It creates Bhaya in the enemies. Shatrunam Madhye, Bhayam, Taragati, your Rupam, your form. At the same time, for your Bhaktas, Atihari, you, Atihari is that Hridaya Atihari. So you are charming, you are pleasant for the same time for your Bhaktas. So our form being the same,
it instills fear in the enemies, whereas it is soothing, it is exceedingly ati is exceedingly charming for the bhakta, for the devotees. So chitte kripa samara samara nishturata cha drishta. Samara is sangrama yuddha, yuddha kshetra. So in the chitta, both compassion as well as nishturata, the nishta, that not giving up, very steady in the yuddha, both are seen, drishta. It is seen in you. Kutra, these two contradictory things can be seen. Therefore, kutra. Kutra drishta kuchit tava kutra chitte kripa samara nishturata cha drishta kutrapi etavat na drishta. Tayi eva drishta. In you alone it is seen. Hey Devi, hey Varade. O Devi, Varada is giver of boons. Varada, Varam Dadati iti Varada. Ye Devi, ye Varade, Bhavanatrayepi Tava Asya Parakramasya Kenopama Bhavatu. Tava Rupam, Te Rupam, Shatrubhayahari, Shatrunam Bhayam, Shatrunam Hridaya Bhayam Karayati, Sadhu Jananam Hridayanam Atihari Bhavati, Tava Rupam. Chitte, Tava Chitte, Kripa Asti, Tama Nishturata api asti. Tava Kripa Drishta, Sama Nishturata api Drishta, Tava Chitte, Toyi Eva, Toyi Chitte Drishta, He Devi, He Varade. Next shloka. त्रैलोक्यमेतदखिलं विपुनाशनेन त्रातं त्वया समरमूर्धनितेऽपि हत्वा त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनितेऽपि हत्वा त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनि तेऽपि हत्वा त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनि तेऽपि हत्वा त्रैलोक्यमेतदखिलं नृपुणाशनेन त्रातं त्वया समरमूर्धनि तेऽपि हत्वा त्रैलोक्यमेतदखिलं नृपुणाशनेन त्रातं त्वया समरमूर्धनि तेऽपि हत्वा त्रैलोक्यमेतदखिलं रिपुनाशनेन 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 त्रातं त्वया समरमूर्धनि तेऽपि हत्वा नीतादिवं रिपुगणा भयमप्यपास्तम् अस्माकमुन्मदसुरारिभवं नमस्ते नीतादिवं रिपुगणा भयमप्यपास्तम् अस्माकमुन्मदसुरारिभवं नमस्ते नीतादिवं रिपुगणाभयमप्यपास्तमस्माकमुन्मदसुरारिभवन्नमस्ते नीतादिवं रिपुगणाभयमप्यपास्तमस्माकमुन्मदसुरारिभवन्नमस्ते नीतादिवं रिपुगणा भयमप्यपास्तम् अस्माकमुन्मदसुरारिभवन्नमस्ते नीतादिवं रिपुगणा भयमप्यपास्तम् अस्माकमुन्मदसुरारिभवन्नमस्ते नीतादिवं रिपुगणा भयमप्यपास्तम् उन्मदसुरारिभवं नमस्ते नीतादिवं रिपुगणा भयमप्यपास्तम् अस्माकमुन्मदसुरारिभवं नमस्ते नीतादिवं रिपुगणा भयमप्यपास्तम् अस्माकमुन्मद
सुरारिभवं नमस्ते नीतादिवं रिपुगणा भयमप्यपास्तम् अस्माकमुन्मदसुरारिभवं नमस्ते त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनि तेऽपि हत्वा नीतादिवं रिपुगणा भयमप्यपास्तम् अस्माकमुन्मदसुरारिभवं नमस्ते त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनि तेऽपि हत्वा नीतादिवं रिपुगणा भयमप्यपास्तम् अस्माकमुन्मदसुरारिभवं नमस्ते त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनि तेऽपि हत्वा नीतादिवं रिपुगणा भयमप्यपास्तमस्माकमुन्मदसुरारिभयं नमस्ते त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनि तेऽपि हत्वा नीतादिवं रिपुगणा भयमप्यपास्तमस्माकमुन्मदसुरारिभयं नमस्ते त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनि तेऽपि हत्वा नीतादिवं रिपुगणा भयमप्यपास्तम् अस्माकमुन्मदसुरारिभवन् नमस्ते त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनि तेऽपि हत्वा नीतादिवं रिपुगणा भयमप्यपास्तम् अस्माकमुन्मदसुरारिभवन् नमस्ते It is Bhavam or त्रैलोक्य Bhayam in your book? Bhavam or Bhavan? Bhavam or Bhayam? Sorry. भयमप्यपास्तम् No. I'm not asking that. Munmada Surari Bhayam or Munmada Surari Bhavam? भवन् नमस्ते No, I'm asking Sindraj, what is in your book? You read it as a Bhayam. It is not Bhayam, it is Bhavam only. भवन् नमस्ते भवन् नमस्ते या भवं चलन्ति भवम् त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनि तेऽपि हत्वा नीतादिवं रिपुगणा भयमप्यपास्तमस्माकमुन्मदसुरारिभवं नमस्ते त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनि तेऽपि हत्वा नीतादिवं रिपुगणा भयमप्यपास्तमस्माकमुन्मदसुरारिभवं नमस्ते त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनि तेऽपि हत्वा नीतादिवं रिपुगणा भयमप्यपास्तम् अस्माकमुन्मदसुरारिभवन् नमस्ते त्रैलोक्यमेतदखिलं रिपुनाशनेन त्रातं त्वया समरमूर्धनि तेऽपि हत्वा नीतादिवं रिपुगणा भयमप्यपास्तम् अस्माकमुन्मदसुरारिभवन् नमस्ते Tratam Rakshitam Etat Akilam Jagat Rakshitam. This entire Jagat is protected by you, Toya. Simple shloka. Toya Etat Akilam Jagat Trilokyam, the three words, is protected. Katam Ripunashanena, by the destruction of the enemies. Ripunashanena etat akilam jagat trilokyam akilam jagat tvaya rakshitam dratam rakshitam protected. Katam samaramurdani tepi hatva tepi hatva samaramurdani. Samara is again sangrama, battle, yuddhakshetra. Samaramurdani, in the midst of the battle. Por munayil, Tamil, if you say. Hatva.
Atva having destroyed. So, Atva. Te is there. Te can be Asuras Tanatva. Can take. Having destroyed. Te Ripuganaha. Te Ripuganaha. Te Ripuganan. Okay. Atva. Okay. That te little bit te because we can connect with the next line. The Murdani Hatva. That Asuran Atva we can. That is, of course, it is there. Asuran only. What else? Atva having killed the Asuras in the battle. Te referring to Asuras. Divam Nitaha, you, te is Ripuganaha, that entire host of enemies. That is Asuraha. Divam Nitaha, you took them, you sent them to heaven. It means you killed them. Divam Gataha means they destroyed. Divam Gataha is the word generally we use. Means somebody dies, Divam Gataha we say. And also by that, Vayamapi apastam asmakam, our fear also is gone. Fear of what? Unmada surari bhavam. Fear caused due to surari is suranam arihi. Enemies of the sura, enemies of the devas. Sura is devas. Enemy of the devas is asura. So caused due to asuras. Unmada surari bhavam. That is mada matsarya we say. That pride, arrogance, that arrogance of the asuras, that fear which is born due to the the the, the arrogant actions, arrogancy of the asuras, that fear asmakam for us, that bayam, apastam, that also is you destroyed, gone. Bayam apastam, our fears have gone. Apastam, our bayam api apastam, asmakam bayam apastam, our fear also gone, which is born due to the mother of the Asurari, that is enemy of the Devas, that is Asuras. Therefore, Namaha te Namaha Namaskaraha to you, Tubhyam Namaha. Up to this, it is in Trishtup Chandas. Now, it will be Anushtup. Shule na pahi no devi pahi kadge na chambike. Shule na pahi no devi pahi kadge na chambike. शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके शूलेन पाहि नो देवी पाहि खड्गेन चाम्बिके शूलेन पाहि नो देवि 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 पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापज्ञानिस्वनेन च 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 घण्टास्वनेन नः पाहि चापज्ञानि स्वनेन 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 च शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके
घण्टास्वनेन नः पाहि चापद्यानि स्वनेन च शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापद्यानि स्वनेन च शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापज्यानिस्वनेन च शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापज्यानिस्वनेन च शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापज्यानि स्वनेन च शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापज्यानि स्वनेन च शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापज्यानि स्वनेन च शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापज्यानि स्वनेन च शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापज्यानि स्वनेन च शूलेन पाहि नो देवि पाहि खड्गेन चाम्बिके घण्टास्वनेन नः पाहि चापज्यानि स्वनेन च पाहि only, not pahi. ह्रस्व So pahi is pahi to protect. Tvam mam pahi, you protect. So tvam mam pahi by au shulena, by shula. Shulena mam pahi, by your shula you protect me. By your khadga, by your sword, ambike, protect me. Ganta swanena. Gantaram karom yadot. We say no in the puja. Ganta puja. Ganta puja. In the beginning of puja, we worship Ganta also. So by ringing the bell, so the sound, from that sound which protects all the negative things are kept away. Kantaram karom yado, we say, but agamatanto devanam gamanatanto rakshasam. Gantaram karom yado, devata kvanalanchanam, we say. So Ganta Swanena by the bell what the Devi is wearing. Naha Asmakam Pahi by your sound of the bell. Then Chapa. Chapa is what is Chapa? Don't split it Chapa. Cha plus Apa. Chapa is the bow. The Chapa Jyanihi by the sound of the bowstring. Chapa is born. Chapa Jyanihi. Naha Asmakam Pahi. Then प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे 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 प्राच्यां रक्ष प्रतीचां च चण्डिके रक्ष दक्षिणे प्राच्यां रक्ष प्रतीचां च चण्डिके रक्ष दक्षिणे
ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी ब्राह्मणेनात्मशूलस्य उत्तरस्यान्तथेश्वरी ब्राह्मणेनात्मशूलस्य उत्तरस्यान्तथेश्वरी ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी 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 प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यान्तथेश्वरी ट्वैस् नो शरणजी Yeah, do it. प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यान्तथेश्वरी प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनात्मशूलस्य उत्तरस्यां तथेश्वरी So प्राच्यां रक्ष प्रतीच्यां रक्ष दक्षिणे रक्ष उत्तरस्यां रक्ष ए चण्डिके संबोधना चण्डिके is not सप्तमी दक्षिणे is सप्तमी उत्तरस्यां प्रतीच्यां प्राच्यां they are all सप्तमी direction प्राच्यै दिशे नमः दक्षिणाय दिशे नमः प्रतीच्यै दिशे नमः उदीच्यै दिशे नमः we say in संध्या वंदनम so प्राच्यां ए चण्डिके संबोधना you protect asmakam naha is there from the previous shloka naha asmakam pracyam protect us in the eastern direction east praticya is west uttara is north dakshina is south in all the directions we protect and uttarasyam brahmanena brahm dhatu brahm means to move around atmashulasya what is atmashula not sachidananda atma atmashula is reflexive pronoun. She has got a shula in her hand. So your shula is here by your shula, by rotating, by whirling your shula, uttarasyam, the uttara disha, northern direction, in the north, ye ishwari tata, ye ishwari sambodhana. Protect us, naha, asmakam, protect. Brahmane, Soumya, Brahmanena meaning in it? Brahmana is Brahm is to move around. So by whirling, by rotating, no, Okay. like that. Saumyani yani rupani trailokye vicharanti te
सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते सौम्यानि यानि रूपाणि त्रिलोक्ये विचरन्ति त्रिलो विचरन्ति ते त्रिलोक्य त्रैलोक्य तत्र त्रैलोक्ये इट्स् ओके सारी त्रैलोक्ये विचरन्ति ते सौम्यानि यानि रूपाणि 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 त्रैलोके विचरन्ति ते सौम्यानि यानि रूपाणि त्रैलोके विचरन्ति ते यानि चात्यर्थघोराणि तैरक्षास्मांस्तथा भुवम् यानि चात्यर्थघोराणि तैरक्षास्मांस्तथा भुवम् यानि चात्यर्थघोराणि चात्यर्थ नाट् यार्थ यानि चात्यर्थघोराणि तैरक्षास्मांस्तथा भुवम् यानि चात्यर्थघोराणि तैरक्षास्मांस्तरेपानुस्वरसन्धि ओके यानि चात्यर्थघोराणि तैरक्षास्मांस्तथा भुवम् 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 यानि चात्यर्थघोराणि तैरक्षांस्तथा भुवम् यानि चात्यर्थघोराणि तैरक्षांस्तथा भुवम् सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि तैरक्षास्मांस्तथा भुवम् सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि तैरक्षास्मांस्तथा भुवम् सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि तैरक्षास्मांस्तथा भुवम् सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि तैरक्षास्मांस्तथा भुवम् सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि तैरक्षास्मांस्तथा भुवम् सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि तैरक्षास्मांस्तथा भुवम् सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि तैरक्षास्मांस्तथा भुवम् सौम्यानि यानि रूपाणि त्रैलोके विचरन्ति ते यानि चात्यर्थघोराणि तैरक्षांस्तथा भुवम् सौम्यानि यानि रूपाणि त्रैलोके विचरन्ति ते यानि चात्यर्थघोराणि तैरक्षांस्तथा भुवम् ते तव
Tava means yours. Te, that is a te. Tava te, iva yogo vam, yushmakam vaha. Te, tava yani rupani soumyani. Atyanta gorani, yani gorani rupani. Trailokye vicharanti. Taihi, taihi, mam, taihi, raksha, rakshasman stata bhuvam. Taihi, raksha. Don't make it rakshaha. Taihi, asman, raksha. Tata bhuvam. So that by which forms, your forms, some forms are pleasant, some forms are gora, very terrible. The forms which you move around in all the three lokas, by that you protect me, you protect us, and protect the world. Taihi, rupaihi, raksha, asman raksha, tata bhuvam raksha. Simple shloka, you can understand. Then last shloka, with that we will stop. Rishiruvacha, we'll see next class. खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः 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 खड्ग शूल गदादीनि यानि शास्त्राणि तेऽम्बिके करपल्लव सङ्गीनि तैरस्मान् रक्ष सर्वतः खड्गशूल गदादीनि यानि शास्त्राणि तेऽम्बिके करपल्लव सङ्गीनि तैरस्मान् रक्ष सर्वतः खड्गशूलगदादीनि यानि चास्त्राणि तेऽम्बिके करपल्लवसङ्गीनि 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 तैरस्मान् रक्ष सर्वतः Raksha is Lot Lakara, Madhyama Purusha, Ekavachanam. Tum Raksha, you protect. Asman, you protect us. Sarvataha, Sarvataha means from all sides. Au, Taihi, Kaihi, Kadga, Shula, Gada, Dini, Adi Padat, other weapons also. All these weapons she holds in her hands. Kadga, sword, Shula, trident, Gada, spear, mace. So Yani, Cha Astrani, other weapons also, Astrani. Ambike, Kara Pallava Sangini. It's a nice saying. Kara is hand. Pallava is sprout. Ankura ityata, sprout. But here, meaning only that her hand is like so soft like the sprout. The, the, like the bud, that like a sprout. Very soft. The tender. And Sangini, that in that hand, all these weapons are there. She holds in her weapons. So by that Taihi, by those weapons, Asman Raksha Sarvataha, protect us from all sides. Then Rishiruvacha, that everything is Rishiruvacha only. And here Rishiruvacha, we will see 28 shloka onwards next class. Om Purnamadav Purnamidham Purnat Purnamudachyate Purnasya Purnamadhaya Purnamevavashishyate Om Shanti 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 Harihi Om
श्रीगुरुभ्यो नमः। हरिः ओम्। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवि प्रसीद परमेश्वरी। विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व परमेश्वरी। ॐ तत्सत्। सर्वं ब्रह्मार्पणमस्तु। धन्यवादः। धन्यवाद धन्यवाद ధన్యవాద శరణ్ हरिओम जी हरिओम जी धन्यवादः।